एषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषा नः यदन्नेनातिरोहति। एतावानस्य महिमा अतो जायागुश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वौदैः पुरुषः। पादोऽस्येहाभवात् पुनः ततो विश्वं व्यक्रामत्। शासनानशने अभि तस्मात् विराट जायत। विराजो अधिपूरुषः स जातो अत्यरिच्यत। पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञम।